नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरलराज्ये विविध विमानपत्तननिस्थानेषु कस्टम्स् संघेन कृतायां सूक्ष्मपरिशोधनायाम् अनधिकृत सुवर्णस्य बृहत् सञ्चयं निगृहीतः अस्ति। अतीत द्विवाराभ्यन्तरे 14 व्यवहारेषु 11 कोटि रूप्यकाणाम् उपरि मूल्यवताम् 8 किलोग्राम् सुवर्णानां सञ्चयानि एव निगृहीतानि। व्यवहारेऽस्मिन् 6 केरलीयाः, 3 तमिळ्नाड् स्वदेशीयाः अभिभाव्य 9 जनाः निगृहीताः सन्ति। आगस्कारिणः सुवर्णं कल्करूपेण शरीरस्य वस्त्रस्य च अधः विमानस्य आसने च निलीय एव लादि। भारतराष्ट्रस्य वित्तताल्पर्याणि संरक्षितुम् अनधिकृत सुवर्ण आनयनं विरोद्धुं कस्टम्स् संघः प्रतिज्ञाबद्धः भवतीति अधिकृताः शपथं कुर्वन्ति च। अनन्तपुरी महानगरपालकः श्री वी राजेश महोदयः 8 दिन अमेरिका राष्ट्र सन्दर्शनार्थं सोमवारे पर्यटनम् आरभत। अमेरिका राष्ट्रे फिलाडेल्फिया देशे सम्पत्स्यमान फोक्काना समारोहे सन्निवेशनार्थमेव अस्य यात्रा। टेक्सास्, वाशिङ्ग्टन् DC, न्यूयार्क्, ह्यूस्टन् प्रभृतिषु देशेषु वसतः केरलसामाजिकान् महाव्यक्तीन् च सह संदृक्ष्यति। विविध महानगरपालिका संघैः सह स्वयं चर्चां नेष्यति च। तिरुवनन्तपुरं महानगरपालिका देशे अन्ताराष्ट्रीय मानकरूपाणां चिकित्साकेन्द्राणां साध्यता पठनं च सह प्रमुख अमेरिका राष्ट्र अर्बुद विदग्धं डॉक्टर MV पिळ्ळै महोदयेन साकं चर्चां नेष्यति च। आगस्ट् मासस्य 10 दिने अनन्तपुरी देशे प्रत्यागच्छतः अस्य अल्पकालिकं दायित्वम् उपनगरपालिका श्रीमती आशानाथ महोदयया निर्वक्ष्यति च। धन्यवादः।